सौमुख्यनामपरिवर्धितमन्त्ररूपौ वैमुख्यभावपरिमार्जनकर्मबद्धौ प्रामुख्यकीर्तिवरदानविधानकर्मौ लक्ष्मीगणेशचरणौ शरणं प्रपद्ये। श्रेष्ठैकदन्तगजरूपनिजानुभाव्यौ गोष्ठीप्रपञ्चितपुनीतकथाप्रसङ्गौ प्रोष्ठप्रदायकसमुन्नतभद्ररूपौ लक्ष्मीगणेशचरणौ शरणं प्रपद्ये। राजद्विलासकपिलाह्वयरूपभासौ भ्राजत्कलानिवहसंस्तुतदिव्यरूपौ सौजन्यभासुरमनोविषयप्रभासौ लक्ष्मीगणेशचरणौ शरणं प्रपद्ये। विभ्राजदात्मगजकर्णिकया सुवेद्यौ शुभ्रांशु सौम्यरुचिरौ शुभचिन्तनीयौ अभ्रङ्कषात्ममहिमौ महनीयवर्णौ लक्ष्मीगणेशचरणौ शरणं प्रपद्ये। लम्बोदरात्मकतनूविभवानुभाव्यौ बिम्बायमानवरकान्तिपदानुगम्यौ सम्बोधिताखिलचराचरलोकदृश्यौ लक्ष्मीगणेशचरणौ शरणं प्रपद्ये। दुष्टासुरेषु विकटीकृतनैजरूपौ शिष्टानुरनचणौ शिखरायमाणौ सृष्टिस्थितिप्रलयकारणकार्यमग्नौ लक्ष्मीगणेशचरणौ शरणं प्रपद्ये। निर्विघ्नराजितपथौ नियमैकवेद्यौ गर्वापनेयचरितौ गणराड्विनोदौ सर्वोन्नतौ सकलपालनकर्मशीलौ लक्ष्मीगणेशचरणौ शरणं प्रपद्ये। गाणाधिपत्यपदवीप्रविभक्तदीपौ प्राणप्रदानकुशलौ प्रविलासभावौ त्राणोत्सुकौ निरतभाग्यविधानशीलौ लक्ष्मीगणेशचरणौ शरणं प्रपद्ये। प्रग्धूमकेतुवरनामविराजमानौ स्वाधीनकर्मकुशलौ समभावभाव्यौ बाधानिवारणचणौ भवबन्धनाशौ लक्ष्मीगणेशचरणौ शरणं प्रपद्ये। ईशौ गणाधिपतिदिव्यपथानुगम्यौ राशीकृतात्मगुणभाग्यविवर्धमानौ आशान्तदीप्तिविभवौ सुकृतात्मदृश्यौ लक्ष्मीगणेशचरणौ शरणं प्रपद्ये। मौळीन्दुकान्तिविशदीकृततत्त्वभासौ केळीविलासरुचिरौ कमनीयशोभौ व्यालोलभक्तिरमणौ वरदानशीलौ लक्ष्मीगणेशचरणौ शरणं प्रपद्ये। श्रेष्ठौ गजाननपुराणकथाविलीनौ श्रेष्ठप्रभावलयिनौ चिरदीप्तिभासौ श्रेष्ठात्मतत्त्वचरितौ शिवदानशीलौ लक्ष्मीगणेशचरणौ शरणं प्रपद्ये। श्रीवक्रतुण्डमुखकान्तिसमानभासौ भावोन्नतिप्रथितसंस्तवनीयशोभौ सेवानुरक्तजनतावनकर्मदक्षौ लक्ष्मीगणेशचरणौ शरणं प्रपद्ये। शूर्पोपमाननिजकर्णविलेख्यवर्णौ दर्पापनोदनचणौ दरहासशोभौ कर्पूरसाम्यविमलौ करुणाविलासौ लक्ष्मीगणेशचरणौ शरणं प्रपद्ये। हेरम्बनामपठनेन विराजमानौ प्रारम्भकार्यफलदानसमर्चनीयौ श्रीरम्यकान्तिविभवौ चिरकीर्तिनिष्ठौ लक्ष्मीगणेशचरणौ शरणं प्रपद्ये। स्कन्दाग्रजत्वपदवीविलसत्प्रभावौ मन्दारसुन्दरसुमार्चितदिव्यरूपौ कुन्दोपमौ कविजनात्मविलासहासौ लक्ष्मीगणेशचरणौ शरणं प्रपद्ये। सौमुख्यनामपरिवर्धितमन्त्ररूपौ वैमुख्यभावपरिमार्जनकर्मबद्धौ प्रामुख्यकीर्तिवरदानविधानकर्मौ लक्ष्मीगणेशचरणौ शरणं प्रपद्ये। श्रेष्ठैकदन्तगजरूपनिजानुभाव्यौ गोष्ठीप्रपञ्चितपुनीतकथाप्रसङ्गौ प्रोष्ठप्रदायकसमुन्नतभद्ररूपौ लक्ष्मीगणेशचरणौ शरणं प्रपद्ये। राजद्विलासकपिलाह्वयरूपभासौ भ्राजत्कलानिवहसंस्तुतदिव्यरूपौ सौजन्यभासुरमनोविषयप्रभासौ लक्ष्मीगणेशचरणौ शरणं प्रपद्ये। विभ्राजदात्मगजकर्णिकया सुवेद्यौ शुभ्रांशु सौम्यरुचिरौ शुभचिन्तनीयौ अभ्रङ्कषात्ममहिमौ महनीयवर्णौ लक्ष्मीगणेशचरणौ शरणं प्रपद्ये। लम्बोदरात्मकतनूविभवानुभाव्यौ बिम्बायमानवरकान्तिपदानुगम्यौ सम्बोधिताखिलचराचरलोकदृश्यौ लक्ष्मीगणेशचरणौ शरणं प्रपद्ये। दुष्टासुरेषु विकटीकृतनैजरूपौ शिष्टानुरनचणौ शिखरायमाणौ सृष्टिस्थितिप्रलयकारणकार्यमग्नौ लक्ष्मीगणेशचरणौ शरणं प्रपद्ये। निर्विघ्नराजितपथौ नियमैकवेद्यौ गर्वापनेयचरितौ गणराड्विनोदौ सर्वोन्नतौ सकलपालनकर्मशीलौ लक्ष्मीगणेशचरणौ शरणं प्रपद्ये। गाणाधिपत्यपदवीप्रविभक्तदीपौ प्राणप्रदानकुशलौ प्रविलासभावौ त्राणोत्सुकौ निरतभाग्यविधानशीलौ लक्ष्मीगणेशचरणौ शरणं प्रपद्ये। प्रग्धूमकेतुवरनामविराजमानौ स्वाधीनकर्मकुशलौ समभावभाव्यौ बाधानिवारणचणौ भवबन्धनाशौ लक्ष्मीगणेशचरणौ शरणं प्रपद्ये। ईशौ गणाधिपतिदिव्यपथानुगम्यौ राशीकृतात्मगुणभाग्यविवर्धमानौ आशान्तदीप्तिविभवौ सुकृतात्मदृश्यौ लक्ष्मीगणेशचरणौ शरणं प्रपद्ये। मौळीन्दुकान्तिविशदीकृततत्त्वभासौ केळीविलासरुचिरौ कमनीयशोभौ व्यालोलभक्तिरमणौ वरदानशीलौ लक्ष्मीगणेशचरणौ शरणं प्रपद्ये। श्रेष्ठौ गजाननपुराणकथाविलीनौ श्रेष्ठप्रभावलयिनौ चिरदीप्तिभासौ श्रेष्ठात्मतत्त्वचरितौ शिवदानशीलौ लक्ष्मीगणेशचरणौ शरणं प्रपद्ये। श्रीवक्रतुण्डमुखकान्तिसमानभासौ भावोन्नतिप्रथितसंस्तवनीयशोभौ सेवानुरक्तजनतावनकर्मदक्षौ लक्ष्मीगणेशचरणौ शरणं प्रपद्ये। शूर्पोपमाननिजकर्णविलेख्यवर्णौ दर्पापनोदनचणौ दरहासशोभौ कर्पूरसाम्यविमलौ करुणाविलासौ लक्ष्मीगणेशचरणौ शरणं प्रपद्ये। हेरम्बनामपठनेन विराजमानौ प्रारम्भकार्यफलदानसमर्चनीयौ श्रीरम्यकान्तिविभवौ चिरकीर्तिनिष्ठौ लक्ष्मीगणेशचरणौ शरणं प्रपद्ये। स्कन्दाग्रजत्वपदवीविलसत्प्रभावौ मन्दारसुन्दरसुमार्चितदिव्यरूपौ कुन्दोपमौ कविजनात्मविलासहासौ लक्ष्मीगणेशचरणौ शरणं प्रपद्ये। सौमुख्यनामपरिवर्धितमन्त्ररूपौ वैमुख्यभावपरिमार्जनकर्मबद्धौ प्रामुख्यकीर्तिवरदानविधानकर्मौ लक्ष्मीगणेशचरणौ शरणं प्रपद्ये। श्रेष्ठैकदन्तगजरूपनिजानुभाव्यौ गोष्ठीप्रपञ्चितपुनीतकथाप्रसङ्गौ प्रोष्ठप्रदायकसमुन्नतभद्ररूपौ लक्ष्मीगणेशचरणौ शरणं प्रपद्ये। राजद्विलासकपिलाह्वयरूपभासौ भ्राजत्कलानिवहसंस्तुतदिव्यरूपौ सौजन्यभासुरमनोविषयप्रभासौ लक्ष्मीगणेशचरणौ शरणं प्रपद्ये। विभ्राजदात्मगजकर्णिकया सुवेद्यौ शुभ्रांशु सौम्यरुचिरौ शुभचिन्तनीयौ अभ्रङ्कषात्ममहिमौ महनीयवर्णौ लक्ष्मीगणेशचरणौ शरणं प्रपद्ये। लम्बोदरात्मकतनूविभवानुभाव्यौ बिम्बायमानवरकान्तिपदानुगम्यौ सम्बोधिताखिलचराचरलोकदृश्यौ लक्ष्मीगणेशचरणौ शरणं प्रपद्ये। दुष्टासुरेषु विकटीकृतनैजरूपौ शिष्टानुरनचणौ शिखरायमाणौ सृष्टिस्थितिप्रलयकारणकार्यमग्नौ लक्ष्मीगणेशचरणौ शरणं प्रपद्ये। निर्विघ्नराजितपथौ नियमैकवेद्यौ गर्वापनि।